ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ आत्वा गिरो ओरथिरिवास्तुः सुतेषु गिर्वणः अभित्वा समनुशतेन्द्रवत्सन्नमातराः आत्वा आशुक्रा अचुच्यवः सुता स इन्द्रगिर्वणः पिबात्वा अस्यान्धस इन्द्र विश्वा आसुते हितं पिबा सोमं मदा आयकमिन्द्रस्येनाभृतं सुतं त्वं हि शश्वतीनां पते राजा आविशामसे सुधेहवं तिरश्च्या इन्द्रयस्त्वा आसपर्यते सुवीर्यस्य गोमतो रायस्पोऽर्धिमहान् असे इन्द्रयस्तेन वे एयसीङ्गिरं मन्द्रामजे एजनत चिकित्विन्मनसन्धियं प्रत्नामृतस्य पिप्युषे एम् तमुष्टवामयङ्गिर इन्द्रमुक्थानि वावृदुः पुरूण्यस्य पौंस्याशिषा आसन्तो वनामहे एतोऽन्विन्द्रं स्तवा आमशुद्धं शुद्धेन साम्ना शुद्धैरुक्थैर्वा आवृध्वांसं शुद्ध आशेर्वा आन्ममत्तु इन्द्रशुद्धो न आगहि शुद्धः शुद्धाभिरोतिभिः शुद्धो रयिन्निधा आरय शुद्धो ममद्धि सोम्यः इन्द्रशुद्धो हिनो रयिं शुद्धो रत्नानि दाशुषे शुद्धो वृत्राणि जिघ्नसे शुद्धो वाजं सिशाससे। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।